सभाभ्यः सभापतिभ्यश्च नमो नमः। समादरणीयेभ्यः भ्यश्च स्वकीयान् स्वकीयं व्याख्यानं अद्यतनः प्रतिपाद्यो विषयः विद्यते ज्ञानलक्षणसन्निकर्षः। ह्यः मया एतत् प्रतिपादितमासीत् यत् नैयायिकाः लौकिकमपि सन्निकर्षं स्वीकुर्वन्ति अलौकिकमपि। तत्र षड्विधाः लौकिकाः सन्निकर्षाः भवन्ति। तच्च मया ये निकर्षाः सन्ति तेषां विषये चर्चा प्रारभ्यते। मुख्यतया लौकिकस्य ज्ञानलक्षणस्य अद्य चर्चा प्रारभ्यते। तत्र सति बहवः प्रश्नाः। यद्यपि कारिकावल्यादि ग्रंथेषु सामान्यतया यदा विवेचनं क्रियते अलौकिक सन्निकर्षाणां तत्र इदं प्रथमतया सामान्य लक्षण सन्निकर्षस्य विवेचनं क्रियते। मया तु क्रमः कश्चन विपर्यस्तः। सामान्य लक्षण सन्निकर्षात् प्रागेव ज्ञान लक्षण सन्निकर्षं प्रतिपादयितुं ममायं प्रयासः। किंचित् वैशिष्ट्यं विद्यते। तत्र वैशिष्ट्यमिदं यत् लौकिक सन्निकर्षानन्तरं लौकिक सन्निकर्षेभ्यः पृथक् यदि कस्यचन सन्निकर्षस्य महदुपयोगित्वम् अस्ति तर्हि स सन्निकर्षः भवति ज्ञानलक्षण सन्निकर्षः। आगामिनि व्याख्याने मया एतत् प्रतिपादयिष्यते यत् सामान्य लक्षण सन्निकर्षः वस्तुतः न्यायपरंपरायां विद्यते। विनापि सामान्य लक्षण सन्निकर्षं सर्वमपि कार्यजातं प्रचलितुम् अर्हति। तत्र काचिदपि समस्या न भविष्यति। परन्तु ज्ञानलक्षण सन्निकर्षं परित्यज्य नैयायिकानां कार्यं न प्रचलति। ज्ञानलक्षण सन्निकर्षस्तु परमावश्यकः। यतोहि तद्विना बहूनां ज्ञानानां बह्वीनां च ज्ञान प्रक्रियाणां विवेचनं दुःशक्यं भविष्यति। अतएव ज्ञानलक्षण सन्निकर्षः सामान्य लक्षण सन्निकर्षात् प्रागेव मया विवेचयितुं प्रारब्धः। तत्र तावत् कस्य लौकिकत्वं कस्य अलौकिकत्वं किं कारणम् अयं सन्निकर्षः अलौकिक सन्निकर्ष रूपेण परिगणितो भवति, किं कारणं संयोगः संयुक्त समवायः इत्येतादृशाः सन्निकर्षाः लौकिक सन्निकर्षत्वेन परिगणिताः भवन्ति। अस्मिन् विषये गदाधरेण व्युत्पत्तिवादे किमपि संकेतितं विद्यते। तत्र गदाधरः वदति यत् लौकिक सन्निकर्षः यत्र विद्यते तं विषयम् आधारीकृत्य अस्माकं व्यवहारः भवति इमं पश्यामि, इमं विषयं पश्यामि। यस्तु लौकिक सन्निकर्षेण संबद्धो न भवति तं विषयम् अधिकृत्य
पश्यामीति व्यवहारो न जायते। अर्थात तत्र लौकिकी विषयता न भवति, अलौकिकी विषयता भवति। यथा सुरभिचन्दनं पश्यामि इति तु व्यवहारः भवति, परंतु सौरभं पश्यामि इति व्यवहारो न जायते। हिन्द्याम् उच्यते चेत् तर्हि एवं वक्तुं शक्यते यत् सुगंधित चंदन को देख रहा हूं, लेकिन सुगंध को देख रहा हूं, एवं व्यवहारः न भवति। तत्र यदि सुगंधेन सह, यदि सौरभेण सह इन्द्रियस्य सन्निकर्षः विद्यते, तर्हि यथा चन्दनम् आधारीकृत्य पश्यामि इति व्यवहारो जायते, तथैव सौरभम् आधारीकृत्य अपि तथा व्यवहारः भवेत् इति प्रश्नः समायाति। अतएव उच्यते यत् यत्र तावत् लौकिकः सन्निकर्षः एव पश्यामि इति व्यवहारः भवति। पुनश्च ह्यः मया किमपि ज्ञानलक्षण सन्निकर्ष विषये संकेतितमासीत्। इदं यत् ज्ञानलक्षण सन्निकर्ष विधया अपि वस्तुनः विशेषणतया एव उपस्थितिर्भवति, विशेष्यतया उपस्थितिस्तस्य वस्तुनः न भवति, तस्य विषयस्य न भवति। यह विषयः ज्ञानलक्षण सन्निकर्षेण ज्ञायते। सर्वथा विशेषणतयैव बोध्यते। तर्हि प्रथमं तावदेतत् चिन्तयामः, किं भवति ज्ञानलक्षण सन्निकर्षस्य स्वरूपम्। तर्हि नाम विद्यते ज्ञानलक्षण सन्निकर्षः। ज्ञानं लक्षणं स्वरूपं यस्य, तर्हि ज्ञानमेव लक्षणं स्वरूपं, तादृशः सन्निकर्षः। तथा च किमायाति, ज्ञानमेव वस्तुतः तस्य सन्निकर्षरूपेण कार्यं करोति। अर्थात यह विषयः ज्ञातः अस्ति, ज्ञानविषयीभूतः, तद् यद् अस्माकं ज्ञानमस्ति, ज्ञानमेव तेन विषयेण सह अस्माकम् इन्द्रियस्य सन्निकर्षः भवति। तस्मात् सन्निकर्षाच्च तस्य विषयस्य अन्यस्मिन्नपि ज्ञाने इत्युच्यते ज्ञानलक्षण सन्निकर्षस्य विषयः। आरिकावल्यां प्रोच्यते विषयो यस्य तस्यैव व्यापारो ज्ञानलक्षणः। यह विषयः तस्य प्रत्यक्षार्थमेव ज्ञानलक्षणो व्यापारः। अर्थात् ज्ञानलक्षण सन्निकर्षेण तस्य विषयस्य भानं भवति। यद् यः विषयः ज्ञातः अस्ति, ज्ञानविषयीभूतः विद्यते, तस्यैव विषयस्य ज्ञानलक्षण सन्निकर्ष विधया पुनरपि भानं भवति। तथा च ज्ञानलक्षण सन्निकर्षः स्वीक्रियते। परन्तु अत्र इदानीं प्रश्नः भवितुमर्हति, किमर्थं तावत् ज्ञानलक्षण सन्निकर्षस्य स्वीकारः? का आवश्यकता विद्यते ज्ञानलक्षण स्वीकारस्य? तावदेवं वृते यदस्तः विशिष्ट बुद्धिं प्रति विषय ज्ञानस्य कारकत्वं भवति इति एषः सामान्यः नियमः। तर्हि विशिष्ट बुद्धिं प्रति विषयज्ञानं कारणं भवति
एतत्तु स्वीकर्तव्यम्। कुतः स्वीकर्तव्यम्? तत्र इदं कारणं भवति यत् एतादृश एव विद्यते अस्माकं समेषाम् अनुभवः। यदि दण्डो न ज्ञातः तर्हि दण्डवद् भूतलम् इत्ययं जायते। तर्हि दण्डवद् भूतलम् इत्याकारकं ज्ञानं प्रति विशिष्टबुद्धिं प्रति प्रथमं दण्डज्ञानं कारणं भवति। दण्डज्ञानाभावे कदाचिदपि दण्ड विशिष्टबुद्धिर्न भवति। तथा विशिष्टबुद्धिं प्रति विशेषज्ञानस्य कारणत्वं स्वीक्रियते। तथा विशेषणज्ञानमेव वस्तुतः ज्ञानलक्षणसन्निकर्षः। अतएव प्रथमं ज्ञानलक्षणसन्निकर्षतया यदि विशेषण ज्ञातं तर्हि तस्य विशेषणस्य विशेषणत्वेन बुद्धिर्भवति तथा च विशिष्टबुद्धिः सम्भवति। उदाहरणतया स्वयं देवदत्तः इत्यत्र स्वयं देवदत्तः इत्याकारकं प्रत्यक्षं जायते। इमुच्यते प्रत्यभिज्ञा। नैयायिकाः वदन्ति तत्र इदं विचारणीयं, स्वयं देवदत्तः इत्याकारिका प्रत्यभिज्ञा कथं जायते? यतो हि एतत्वत्र स्वीकर्तव्यम् अस्यां प्रत्यभिज्ञायां स्मरणस्यापि आवश्यकता विद्यते। तत्तांशः अत्र भासते। स तत्तांशस्तु लौकिकसन्निकर्षाधितमसितो न भवितुमर्हति। कश्चिदपि लौकिकः सन्निकर्षः तत्तां प्रत्यक्षीकर्तुं न प्रभवति। तर्हि तत्तां प्रत्यक्षीकर्तुं यदि न प्रभवति तर्हि तत्तायाः भानं कथं भवति? इदं तु अवगम्यं स्वीकर्तव्यं यत् अयं तत्तांशः चक्षुषा साक्षात् नैव प्रत्यक्षीक्रियते। पुनश्च यदि कश्चन जनः देवदत्तं प्रथमं नैव दृष्टवान्, कालान्ते देशान्तरे, तर्हि तस्य स्वयं देवदत्तः इत्याककं ज्ञानं न जायते। कस्य स्वयं देवदत्तः इति ज्ञानं जायते? यः कदाचित् कालान्तरे देशान्तरे देवदत्तं दृष्टवान्, इदानीं तु देवदत्तं पुनः पश्यति। यदि प्रथममेव देवदत्तं कश्चन पश्यति तस्मिन् काले कश्चिदपि स्वयं देवदत्तः इति ज्ञानं न जायते। तथा च अन्वय व्यतिरेकाभ्याम् एतत् निश्चेतव्यं यत् स्वयं देवदत्तः इति ज्ञानं प्रति संस्कारस्य सत्ता आवश्यकी। पूर्वानुभवस्य सत्ता आवश्यकी प्रथमं। पुनश्च पूर्वानुभवः विनष्टः। विनष्टेन पूर्वानुभवेन किमपि कर्तुं न शक्यते। विनष्टः यः पूर्वानुभवः तज्जन्यः संस्कारः भवितुमर्हति, आरस्य उपयोगः भवति। आयाति। तर्हि किम् आयातम्? यत् स्वयं देवदत्तः इति ज्ञाने संस्कारः अपेक्षितः भवति, इंद्रिय सन्निकर्षः अपेक्षितः भवति, लौकिकः इंद्रिय सन्निकर्षः। तदानीं ज्ञानं भवति स्वयं देवदत्तः। परन्तु किं संस्कार इंद्रियो किं वा इंद्रियः संस्कारस्य एतौ मिलित्वा किमपि ज्ञानम् उत्पत्तुं प्रवतः? नैयायिकाः वदति न प्रवतः। कुत इति चेत् यद्येवं स्यात् तर्हि जाति
जाति सांकर्यं नाम एकं स्मरणात्मकं ज्ञानं, संस्कारजन्यत्वात् स्मृतित्वापत्तिः, इंद्रियजन्यत्वात् प्रत्यक्षत्वापत्तिः। तर्हि किं स्वीकर्तव्यं? कि इंद्रियजन्यत्वात् तस्य प्रत्यक्षत्व स्वीकार्यं, किं वा संस्कारजन्यत्वात् तस्य स्मृतित्वं स्वीकर्तव्यम्। अतएव अत्र एवं प्रकारेण प्रश्ने समुपस्थिते नैयायिकाः एवं ब्रूयते यत् वस्तुतः अत्र स्थले संस्कार साक्षात् कारणं न भवति, अपितु संस्कार द्वारा स्मृतिर्जन्यते। स्मृतिश्च तत्र प्रत्यक्षं प्रति उपयोगिनी भवति। स्मृति या उपयोगिनी भवति तथा च संस्कार द्वारा या स्मृतिर्जयमाना सा स्मृतिरेव वस्तुतः ज्ञानलक्षणः सन्निकर्षः। तर्हि तेन ज्ञानलक्षणसन्निकर्षेण यः अर्थः पूर्वम् अनुभूतः तेन अर्थेन सह इन्द्रियस्य सन्निकर्षः सन्नतः, तथा च स्वयं देवदत्त ज्ञानम् इंद्रियार्थ सन्निकर्षं प्रति तथा च अस्य ज्ञानस्य प्रत्यक्षः। इंद्रियार्थ सन्निकर्ष उत्पन्न इति कथनेन केवलं लौकिक सन्निकर्षोत्पन्नत्वमेव भविष्य इति न, कदाचित् अलौकिक सन्निकर्षोत्पन्नः भवितुमर्हति, कदाचित् लौकिक सन्निकर्षोत्पन्नतापि भवितुमर्हति। अतएव अस्य ज्ञानस्य इन्द्रियार्थसन्निकर्षोत्पन्नत्वात् अस्य प्रत्यक्षः। अत्र एकम् उदाहरणान्तरं द्रष्टव्यम्। शुक्तौ यदा रजतः हन्तिर्भवति, रज्जौ वा यदा अयं सर्पः हन्तिर्भवति, तत्र भ्रान्तिकाले अस्माकं सर्वेषाम् एतादृशः अनुभवः विद्यते यत् रजतमिदं पश्यामि, रजतमिदं पश्यामि। पुनश्च तत्र एतादृशो अनुभवः विद्यते यत् अयं सर्प इति पश्यामि। तर्हि अयं सर्प इति पश्यामि, इदं रजतमिति पश्यामि, एतादृशः यः अनुभवः विद्यते सः अनुभवः उपादनीयः। उपपादयितुं शक्यते, तत्रापि इन्द्रियार्थ सन्निकर्षोपनाश्यति। कथं सर्पत्वेन सह रजतत्वेन सह वा इन्द्रियस्य चक्षुषा लौकिकः सन्निकर्षः भवति, भवति। यतोहि यदि लौकिकः सन्निकर्षः भवेत् तर्हि लौकिकः सन्निकर्षः कालान्तरे बाधितः न स्यात्। तथा च नेदं रजतम् इति प्रतीतिर्भवति, न सर्पः इति प्रतीतिः भवति। तर्हि नायं सर्पः इति प्रतीतिर्या जायमाना, नेदं रजतम् इति या प्रतीतिः जायमाना सा प्रतीतिः तस्य लौकिकसन्निकर्षेण ज्ञानं न भवति इति सिद्धान्ततः प्रतिपादयति। तथा च तत्र अलौकिकः एव सन्निकर्षः भवति इति स्वीकर्तव्यम्। अलौकिकेन एव सन्निकर्षेण तत्र रजतत्वस्य सर्पत्वस्य भानं भवति इति नैयायिकाः ब्रुवते। तथा च परन्तु तत्र एक आवश्यकं भवति यत् यस्य तथा भानं भवति ज्ञानलक्षणसन्निकर्षः, तस्य सर्वदापि प्रकारतया एव भानं भवति। काचित्
विशेष्यतया न भासते। अतएव एतेषु सर्वेषु ज्ञानेषु यत् लौकिकसन्निकर्षेण भासते तद विशेष्यतया भाति, यत्तु अलौकिकसन्निकर्षेण भाति तद विशेषणतया भाति। यह अस्मादेव कारणात् मया प्रोक्तमासीत् यत् वायौ रूपाभावः चक्षुषा प्रत्यक्षीकर्तुं शक्यते लौकिकसन्निकर्षेण, परन्तु वायु रूपाभावान इत्याकारकः अनुभवो न भवति, इत्याकारकं प्रत्यक्षात्मकं ज्ञानं न भवति। यतो हि वायोः चक्षुषा प्रत्यक्षीकरणं शक्यते कर्तुं। चक्षुः रूपवद् ग्रहणे एव सक्षम, रूप विशिष्ट ग्रहणे। अतएव यदि रूप विशिष्ट ग्रहणे एव चक्षुः सक्षममस्ति तत्र रूपाभाववद् ग्रहणं तो चक्षुषा संभवति, परंतु रूपाभाव विशिष्टस्य वायोः ग्रहणं तो न संभवति। नैयायिकाः वदन्ति यत् वायौ रूपाभावः इत्याकारकं प्रत्यक्षं प्रथमं जायते, तदनन्तरं रूपाभावान् वायुः इत्याकारकं मानसं ज्ञानं भवति इति स्वीकर्तुं शक्यम्। यदा प्रत्यक्षं भवति तत्प्रत्यक्षं सर्वत्रापि स्थले यत्र लौकिकसन्निकर्षः नास्ति तत्रापि ज्ञानलक्षणसन्निकर्षः स्वीकर्तुं शक्यः। ज्ञानलक्षणसन्निकर्षेण तु व्यवहारः अनुभवः स्थापयितुं शक्यः इति नैयायिकानाम् अभिमतम्। परन्तु तत्रैव सन्ति बह्व्यः समस्याः। यतो हि ज्ञानलक्षणसन्निकर्षस्तु केनचिदपि वस्तुना कस्यचिदपि इन्द्रियस्य संभवति। तर्हि सर्वमपि वस्तु ज्ञानलक्षणसन्निकर्षविधया एव ज्ञातुं शक्यम्। यद्देवमस्ति चेत् अनुमानमपि ज्ञानलक्षणसन्निकर्षे द्वारा एव भवितुमर्हति। तथा हि कथं पश्यतु, अनुमानस्थले पर्वतः वह्निव्याप्य धूमवान् इत्याकारकं ज्ञानं सञ्जातं, परामर्शात्मकं ज्ञानं सञ्जातं पर्वतः वह्निव्याप्य धूमवान्। तत्र वह्नेः ज्ञानं तु सञ्जातमेव। तर्हि वह्नेः ज्ञानं यदा सञ्जातं तदा परामर्शे स्मरणतया, यतो हि वह्निः स्मृतः भवति, वह्निव्याप्यो धूमः इति स्मरणं सञ्जातम्। तर्हि वह्निव्याप्यो धूमः इति स्मरणं सञ्जातम्, अत एव वह्नेः ज्ञानं सञ्जातं। तर्हि वह्निज्ञानानन्तरं पर्वतः वह्निमान् इत्याकारकं ज्ञानं यजायते, तज्ज्ञानम् अनुमितिरूपं कुतः स्वीकर्तव्यं भो? तस्य ज्ञानस्य प्रत्यक्षता एव कुतो न स्वीकर्तव्या? पर्वतस्तु प्रत्यक्षी क्रियते एव, पर्वतस्तु इन्द्रियेण सम्बद्ध एव विद्यते। सत्यं यथा पश्यतु, सोऽयं देवदत्तः इति उदाहरणं पश्यतु। देवदत्तस्तु चक्षुषा लौकिकसन्निकर्षेण सम्बद्धः। देवदत्ते या तत्ता सा लौकिकसन्निकर्षेण न सम्बद्धा। तत्र लौकिकसन्निकर्षः आसीत्, तत्र सः अलौकिकः ज्ञानलक्षणसन्निकर्षः विद्यते। तस्याः तत्तायाः भवान् प्रकारतया भानं स्वीकरोति। अत्र तु वह्नेः प्रकारतया भानं न स्वीकरोति।
यतोहि अत्र तो भवान् वदति पर्वत वन्यमान इत्याकारकम् इत्याकारिका अनुमितिर्जायते, तत्र भवान् वदति सोऽयं देवदत्ता इति प्रत्यभिज्ञा जायते, प्रत्यक्षं जायते। तर्हि द्वयोः किमुत्तरं भवति? उभयथापि उभयत्रापि समानैव पद्धतिः, समानैव रीतिः। यदि समानैव रीतिः तर्हि समान एव पन्थाः स्वीकर्तव्यः। कुतो न भवान् एकैव पद्धत्या उभयत्रापि स्वीकरोति इति प्रश्नः। न केवलम् अयमेव प्रश्नः समुपस्थितो भवति, अपि तु तथैव शाम्बोधस्थले शाम्बोधसे किं भवति? यः नीलो घटः, नीलो घट इति यदा उच्यते तदा नीलस्य घटस्य च द्वयोरपि, नीलस्य घटस्य च द्वयोरपि उपस्थितिः संजायते। प्रथमम् पदार्थोपस्थितिः, पदार्थोपस्थितिर्नाम पदार्थस्मरणम्। पदार्थस्मरणं संजातं तदनन्तरं शब्दबोधः भवति। तर्हि अत्रापि कुतो न ज्ञानलक्षणसन्निकर्षेणैव निर्वाहः। नीलो घटः इति प्रत्यक्षं भवति। तत्र नैयायिकः एवं ब्रुवते यत् नैतत् एतत् मतद्वयं तत्र वेदान्तिभिः आक्षेपद्वयम् एतत् वेदान्तिभिः वेदान्तविभागादौ ग्रन्थेषु अन्यत्र च उपस्थापिताः। इमाः समस्याः उपस्थापिताः वेदान्तिभिः अन्यत्र ग्रन्थेषु वेदान्तपरिभाषादिषु समुपस्थापिताः। तत्र एवम् अवगन्तव्यम्, शब्दस्य शाब्दबोधस्य अलौकिक सन्निकर्षवशात् ज्ञानं न भवति। अस्य उत्तरं तु अत्यन्तं सरलम्। तत्र काचिदपि समस्या न भवति। कुतो न भवति? तत्र कारणमिदम्, यत् पूर्वमेव मया उक्तमासीत् यत् ज्ञानलक्षणसन्निकर्षविधेयः तस्यैव भानं भवितुमर्हति यत् प्रकारतया भासते। नीलो घटः इत्यत्र घटोपि स्मरणेन सागः, पुनश्च नीलपदार्थोपि स्मरणेनैव समागतः। तर्हि तस्य विशेषणरूपेण कस्य विशेष्यरूपेण भानं स्यात्? न एकस्यापि तत्र विशेष्यतया भानं संभवति। विशेषणतया तो भानं कदाचित् संभवति, परन्तु केन सह विशेषणतया अन्वितः भवेत्? स अर्थः केन विशेषणतया अन्वितः भवेत्? कश्चायम् अर्थः विशेषणतया अन्वितः भवेत्? अतएव तत्र शाब्दबोधस्थले ज्ञानलक्षणसन्निकर्षेण कथञ्चिदपि निर्वाहो न भवितुमर्हति। यतोहि ज्ञानलक्षणसन्निकर्षेण यदि कस्यचिदपि भानं भवति तर्हि तद्भानं केवलं प्रकारतया एव भवितुमर्हति, न तु विशेष्यतया। अस्तु, अनुमितिस्थले का कथा? कुतो न अनुमितिस्थले तस्य भानं भवेत्? तत्र उच्यते अनुमितिस्थले वह्नेः पर्वते विशेषणतया ज्ञानलक्षणसन्निकर्षेण भानम् अस्मात् कारणात् न भवति। यतोहि तत्र सन्ति बहवः पदार्थाः स्मरणशयीभूताः। यदि ज्ञानलक्षणसन्निकर्षेणैव तेषां तत्र वह्ने भानं वर्तते स्यात् तर्हि अन्येषामपि विषयाणां वह्नौ भानम् आपतति, पर्वते भानम् आपतति विशेषणतया। तथा तु न भवति। किन्तु अनुमितिस्थले केवलं वह्नेरेव नियन्त्रितस्य वह्ने प्रकारे भानं भवति। अतएव
प्रकारतया भानं यतस्य भवति नियन्त्रिततया, तस्मादेव कारणात् तस्य यद्भानं भवति तद्भानं प्रत्यक्षवशात् ज्ञानलक्षणसन्निकर्षवशात् न जायते, किंतु तद्भानं वस्तुतः अनुमितिवशात् जायते। अनुमान प्रमाणस्य माहात्म्येन तद्भानं जायते। अनुमान प्रामाणस्य इदमेव माहात्म्यं यत् तत्र वह्ने व्याप्यो धूमः, धूमवशात् तत्र वह्नेः स्मरणं संजातम् इति केवलं तत्र नास्ति, अपितु वह्ने व्याप्यो धूमः, धूमस्य स्मरणं तत्र संजातं वह्ने व्याप्यत्वेन। तर्हि इव वक्तुं शक्यते यत् वह्निव्याप्य धूमवान् इति यत् ज्ञानं जायते तज्ज्ञानं वस्तुतः ज्ञानलक्षणसन्निकर्षविधया जायते। यतो हि प्रथमं धूमवान् पर्वतः इति प्रत्यक्षम्, धूमशेषणत्वेन वह्निव्याप्तेः स्मरणं, धूमस्य तु प्रत्यक्षतः ज्ञानम्, धूमविशिष्टस्य पर्वतस्य प्रत्यक्षतः ज्ञानम्। तत्र धूमे वह्निव्याप्तेः ज्ञानलक्षणसन्निकर्षविधया उपस्थितिः भवति, तथा च ज्ञानलक्षणसन्निकर्षविधया तस्याः उपस्थितेः सञ्जातत्वात् वह्निव्याप्य धूमवान् पर्वतः इति यत् ज्ञानं भवति तज्ज्ञानं ज्ञानलक्षणसन्निकर्षमाहात्म्येन भवति इति तु स्वीकर्तुं शक्यते। परन्तु वस्तुतस्तु तत्र यत्किञ्चिदपि ज्ञानम् एतादृशं भवति, मानसं यत्किञ्चिदपि ज्ञानं भवति तत्सर्वमपि यद्यपि तत्रापि चिन्तनीयं, यतो हि ज्ञानमात्रस्यैव वस्तुतः मानसत्वं भवति। कर्मज्ञानं मानसं भवति यदि मनोजन्यत्वेन मानसत्वं स्यात्, तर्हि कस्य केवलं मनोजन्यत्वेन मनसत्वं न भवति, अपितु अन्येषां प्रमाणानां व्यापारः भवेत्। यन्मनोजन्यं तन्मानं भवति। यदि तु अन्येषां प्राणानां व्यापारः तत्र विद्यते, यथा गङ्गेशोपाध्यायः वदति यद् असाधारणं सहकारिणम् असाध्य मनो बहिर्गोचरां प्रमेयं प्रमाण। कस्य प्रमाणत्वं? यत् असाधारणं कारणम् आदाय प्राप्य मनः बहिर्गोचरां प्रमां जनयति, तत्प्रमाणं भवति। तथा च किं तत्र असाधारणं कारणम् इति चिन्तनीयं, विचारणीयम्। तर्हि यदि तत्र असाधारणकारणत्वेन विचारः क्रियते तर्हि वस्तुतः असाधारणकारणत्वेन तत्र अलौकिकः सन्निकर्षो न ज्ञायते, किन्तु व्याप्ति विशिष्ट पक्षधर्मता ज्ञानं तत्र स्मायाति असाधारणकारणत्वेन। यतो हि व्याप्ति विशिष्ट पक्षधर्मता ज्ञाने अस्ति, तत्र पर्वतवह्निमान् इत्याकारकं ज्ञानं भवति। अतएव व्याप्ति विशिष्ट पक्षधर्मता ज्ञानस्य तत्र कारणत्वं भवति, तदेव तु अनुमानं प्रमाणम्। अतएव अनुमान प्रमाणस्थलेपि तथा च एवं अवगन्तव्यं यत् अन्यत्रापि स्थलेषु यत्र प्रमाणतया उपस्थितं भवति प्रत्यक्षं किं वा अन्यत् किञ्चिदपि प्रमाणम् उपस्थितं भवति, तत्र सर्वत्रापि स्थले यया कयाचित् रीत्या ज्ञानस्य कारणत्वं स्वीकर्तुं ज्ञानं समुपस्थितमेव भवति, परन्तु ज्ञानस्य समुपस्थितत्वेपि सर्वत्र ज्ञानलक्षणसन्निकर्ष एव विद्यते इति न वयं कथम्। यतो हि तत्र एवं वस्तुतः निर्धारणीयम्
यत् स्थले ज्ञानस्य प्रत्यक्षत्वं विद्यते। प्रत्यक्षत्वं यत्र यतोहि तत्र कथम् अनुभवः, कस्य ज्ञानस्य प्रत्यक्षत्वं, कस्य ज्ञानस्य अमितित्वं, कस्य उपमितित्वं, कस्य शाब्दत्वम् इति कथं निर्धारणीयम्। तत्र उच्यते यत् एतत् सर्वं निर्धारणीयम् अनुभववशात्। यथा हि तावत् अस्माकम् अनुव्यवसायो जायते तद्बलादेव कस्यचित् ज्ञानस्य प्रत्यक्षत्वं, कस्यचन ज्ञानस्य अनुमितित्वं, कस्यचन उपमितित्वं, शाब्दबुद्धत्वं, शाब्दबोधरूपत्वं वा निर्धारणीयम्। तथा च यस्मिन् स्थले अनुव्यवसायबलात् कस्य ज्ञानस्य प्रत्यक्षत्वं सिद्धं भवति, तत्र कथमेतत् प्रत्यक्षं भवितुमर्हति, यदि सन्निवेशो स्यात् इति धिया तत्त्वायान्तरा सत्वात् ज्ञानलक्षणस्य सन्निकर्षस्य कल्पना। यतः अनुभवः तत्र ज्ञानलक्षणसन्निकर्षः तत् विद्यते इति हेतोः तत्र सर्वत्रापि तस्य ज्ञानस्य अनुमानादिजन्यस्य अनुमितेः शाब्दबोधस्य वा प्रत्यक्षप्रमितिरूपता न व्यवस्थापयितुं शक्या। यतोहि व्याख्यानस्य प्रारम्भे एव मया एतत् प्रोक्तमासीत् यत् यदि ज्ञानं भवति तत्सर्वमपि ज्ञानं, यद्विष्टज्ञानं भवति तत्सर्वमपि ज्ञानं विशेषणज्ञानजन्यं भवति। यतोहि सर्वापि विशिष्टे बुद्धिः विशेषणज्ञानजन्या। तथा च किमायाति, केवलम् एकमेव तादृशं ज्ञानं भवति यद् विशिष्ट विशेषणज्ञानजन्यं न भवति। किं तत् ज्ञानं? निर्विकल्पकात्मकं ज्ञानं, शुद्ध संवेदनात्मकं ज्ञानं, विशेषज्ञानजन्यं न भवति। अन्यत्तु सर्वमपि विशिष्टज्ञानं विशेषणज्ञानजन्यं। तदा च यदा उच्यते यत् ज्ञानलक्षणसन्निकर्षः तत्र विद्यते, तर्हि ज्ञानलक्षणसन्निकर्षः वस्तुतः विशिष्टबुद्धिं प्रति विशेषज्ञानस्य कारणत्वं भवति इति धिया तत्र विशेषणज्ञानेन विशेषणज्ञानं प्रथम सन्नतमस्ति, तेन विशेषणज्ञानेन विशेषणत्वेन तस्य विषयस्य भानं भवति। अतएव विशेषणज्ञानं कुत्र कारणं भवति? ज्ञानलक्षणसन्निकर्षः यस्य ज्ञानमस्ति तस्य भाने एव कारणं भवति, अन्यस्य भाने कारणं न भवति। इष्टबुद्धि विशेषणज्ञानस्य या कारणता भवति सा अपरा कारणता। ज्ञानलक्षणसन्निकर्षः यः भवति स तु यस्य भानं तस्य यस्य यद्विषयेण विषयकं ज्ञानमस्ति तद विषयकमेव भानं भविष्यति। तद विषयकत्वं ज्ञाने निर्धारयति, प्रत्यक्षे निर्धारयति ज्ञानलक्षणसन्निकर्षः। एतदर्थं ज्ञानलक्षणसन्निकर्षस्य स्वीकारः। तथा च यत्र स्थले अनुभवव्यवस्थित्या तद्व्यवस्थितं भवति, यथा कस्यचन ज्ञानस्य मानसत्व मानप्रत्यक्षरूपता व्यवस्थापिता, यथा पर्वतः वह्निव्याप्य धूमान् इत्याकारकः मानसः प्रत्यक्ष मानसः मानसं प्रत्यक्षम्। तत्र कथं वह्निव्याप्य धूमस्य भानं भवति? तत्र उच्यते वह्निव्याप्य धूमस्य भानं ज्ञानलक्षणसन्निकर्षेण भवति इति वक्तुं शक्यम्। परन्तु यतोहि कथमायाति वह्निव्याप्य, वह्निव्याप्यो धूमः स्मरणवशादायाति। तथा च एतत् स्वीकर्तव्यं यत् कुत्रचिदपि
संस्कारवशात् किमपि नास्ति, अपि तु स्मरणं सञ्जायते, तत्र अयं क्रमः भवति। प्रथमं तत्र इन्द्रियसन्निकर्षानन्तरं यदा सोऽयं देवदत्तः इत्यत्र इन्द्रियसन्निकर्षानन्तरं लौकिकसन्निकर्षानन्तरं यदा निर्विकल्पकात्मकं ज्ञानं जातं, तदनन्तरं तत्तः स्मरणं भवति संस्कारोद्बोधनशः। तर्हि स्मरणानन्तरं स्वयं देवता ज्ञानं भवति। तथा च स्मरणं प्रथमं भवति, तदनन्तरं स्वयं देवदत्तः इति। एतन्नास्ति यत् संस्कारद्वारा साक्षादेव स्वयं देवदत्तः इति ज्ञानं जनयति। इंद्रिय सन्निकर्षो इन्द्रियस्य लौकिकः सन्निकर्षः यः भवति, अलौकिकस्य यः सन्निकर्षः भवति, तौ द्वौ मिलित्वा स्वयं देवदत्तः ज्ञानं जनयतः इति नास्ति। स क्रमस्तु न अस्माभिः अनुभूयते। कुतो न अनुभूयते? यतोहि तत्र नैयायिकानां सिद्धान्तः विद्यते, सर्वाणि ज्ञानानि न तावत् प्रत्यक्षीक्रियन्ते। यथानुभवं व्यवस्था कस्यचित् ज्ञानस्य प्रत्यक्षं भवति, कस्यचित् ज्ञानस्य तु प्रत्यक्षं न भवति। यत्र अनुव्यवसायः जायते तत्र तस्य प्रत्यक्षत्वं स्वीक्रियते, यत्र तु अनुव्यवसायः न जायते न तस्य तत्र प्रत्यक्षं स्वीक्रियते। तर्हि यत्र सर्वत्रापि स्थले यत्र कुत्रचिदपि ज्ञानानां प्रत्यक्षत्वं यत्र स्थितं प्रतिपादनं विद्यते, तस्मिन् स्थले कस्य विषयस्य भानं न भवति, भानं भवितुं नार्हति, लौकिकसन्निकर्षाभावात् तस्य विषयस्य भानार्थम् अस्माभिः अलौकिकः कश्चन सन्निकर्षः स्वीक्रियते। स चायम् अलौकिकः सन्निकर्षः भवति ज्ञानलक्षणसन्निकर्षः। सोऽयं ज्ञानलक्षणसन्निकर्षः यदि स्वीक्रियते तर्हि बहुत्र स्थलेषु ज्ञानविवेचनावसरे समस्या न भवति। अन्यथा तु केवलं साक्षादेव कार्यकारणभावः अनैव रीत्या स्वीक्रियते यत् एकं ज्ञानं भवति, तत्र केवलं संस्कारस्य कारणत्वम्, अर्थात् केवलं संस्कारस्य कारणत्वम्, इन्द्रियस्य कारणत्वम्। तर्हि यदि केवलम् अनयोरेव कारणत्वं स्वीक्रियते तर्हि महती समस्या समायाति। कया रीत्या स्वयं देवदत्तः इत्यादीनां ज्ञानानां व्याख्यानं कर्तुं शक्यं? कया रीत्या तत्र इदं रजतम् इत्याकारक भ्रमरूपाणां ज्ञानं कथं भवितुमर्हति? एतत् सर्वं कथं स्वीकर्तव्यम् इति समस्या आयाति। अतः एव सर्वत्रापि यत्र कस्यचन अनुभवः तथा न भवति तत्र एकसीकः। तथा च सुरभिचन्दनम्, एतत् बहु विवादं भवति। सुरभिचन्दनं, सुरभिचन्दनम् इत्याकारकं ज्ञानं भवति। अस्य ज्ञानस्य प्रत्यक्षरूपता स्वीकर्तव्या न वा इति विवादः। नैयायिकाः वदन्ति सुरभिचन्दन इति ज्ञानस्य प्रत्यक्षता स्वीकर्तव्या। कुतः? तथैव अनुभवात्। तत्र तथैव अनुभवात् यथा पर्वते धूमं दृष्ट्वा कश्चन वह्निम् अमिनोति, तत्र अहं वह्निम् अनुमिनोमि इत्याकारकः अनुव्यवसायः जायते। तस्माद् अनुव्यवसायात् तस्य ज्ञानस्य अनुमितिरूपता स्थाप्यते।
परंतु यदा तु स्वरि चंदनम दृष्टा स्वरि चंदनम इत्याकारकं ज्ञानं जायते तत्र सौरभस्य दाने भानं तु भवति, सौरभ विशिष्टस्य चन्दनस्थाने भवति, परन्तु सौरभ विशिष्ट चन्दने न भवति, तद्भानं अनित्य न भवति। कुतः? अनित्य यदि तत्र सौरभस्य भानं भवेत् तर्हि विलम्बो जायेत, स तु विलः नानुभूयते। तो अनित्य कदा भवति? तत्र व्याप्ति स्मरण परामर्शादिना तत्र व्यवधानं भवति, परन्तु अत्र तथा व्यवधानं नानुभूयते यथा परवह्निमान् इत्येतस्मिन् स्थले व्यवधानम् अनुभूयते। अतएव तत्र सौरभस्य भानार्थं ज्ञानलक्षणः सन्निकर्षः स्वीक्रियः। तत्रापि एवं सिद्धान्तः प्रतिपाद्यते यत् कदाचित् सौरभस्य भानं तु सामान्यलक्षणः सन्निकर्षेणापि भवितुमर्हति। सामान्यलक्षण ज्ञानलक्षणयोः द्वयोः कश्चन भेदः अस्ति, तत्तु सामान्यलक्षणविवेकवरे श्वः प्रतिपादयिष्यामि। परन्तु सामान्यलक्षणया सामान्यं भवति सन्निकर्षात्, तेन सामान्य विशिष्टस्य भानं भवति। अर्थात सामान्य लक्षणया यह धर्मः सामान्यत्वेन गृहीतः तद्धर्माश्रयस्य भानं भवति। ज्ञानलक्षणेन तु यस्य ज्ञानं भवति तस्यैव भानं भवति। इदोरनिर्भिदः। अतएव सुरभिचन्दनम् इत्यत्र यद्यपि सौरभस्य भान सामान्य लक्षणयापि भवितुमर्हति, परन्तु सौरभत्वस्य भानं तु ज्ञानलक्षणात् निकर्षेण भवति इति निष्कर्षः। सौरत्व सामान्य लक्षणया सौरस्य भानं तु भवितुमर्हति, परन्तु तत्र सौरभत्वस्य भानं केन प्रकारेण भवेत् इति समस्या। तदर्थं ज्ञानलक्षण सन्निकर्षस्य निर्वाहः। तथा च एवं समागतम् यत् सामान्यलक्षण पृथक्त्वेन ज्ञानलक्षणस्य स्वीकारः आवश्यकः। वस्तुतस्तु सामान्यलक्षण स्वीकारस्यैव अपेक्षा नास्ति, तत् श्वः प्रतिपादयति, परन्तु ज्ञानलक्षण स्वीकारः आवश्यकः। स यदि न स्वीक्रियते चेत् तर्हि सर्वत्रापि सस्याः भविष्यन्ति। ज्ञानानां विवेचनं कदाचिदपि शक्यं न भविष्यति। यतो हि यत्र अनुभवः अस्ति तत्सः अनुभवः कथंचित् व्याख्येयः, कथंचित् स अनुभवः सम्पादनीयः। तथा च इदं रजतम् इति अनुभवः भवति, तत्र च रजतमिदं पश्यामि इति अनुभवः, सोऽयं देवदत्तः इति अनुभवः भवति। परन्तु तत्र इयं प्रत्यभिः अयम् अनुव्यवसायोऽपि जायते यत् सोऽयं देवदत्तः इति पश्यामि, सुरभिचन्दनं पश्यामि। तर्हि एतादृशाः अनुभवाः जायमानाः ज्ञानलक्षणस्य सन्निकर्षस्य साधकाः भवन्ति। यतो हि ज्ञानलक्षण सन्निकर्षं विहाय एतेषां व्यवस्था न कदाचिदपि कर्तुं शक्या। परन्तु यथा मया पूर्वं प्रतिपादितमासीत्, आरब्धमासीत् यत् विशिष्टबुद्धिं प्रति विशेषणज्ञानं कारणम्, परन्तु विशिष्टबुद्धिं प्रति विशेषणज्ञानस्य कारणताया भवति, केवलं तया कारणताया एव ज्ञानलक्षणसन्निकर्षस्य प्रभावो जायते। यतो हि तत्र किं भवति, यत्र तावत् ज्ञानलक्षणया
कुत्रचित् ज्ञानलक्षण विषय मुख्य विशेष्यकं मानसं ज्ञानं भवति, तत्र विशेषण ज्ञान कारणतया निर्वाहः न भवति। यथा तत्र इदं तावत् अनया रीत्या एतद् अवगन्तव्यम्। यथा धूमज्ञानवान् अहम् इति ज्ञानं जातम्, तर्हि धूमज्ञानवान् अहम् इत्याकारक ज्ञानं सञ्जातम्। अस्मिन् ज्ञाने अहमर्थः विशेष्यः भवति, तत्र धूमज्ञानं प्रकारः भवति। तद् धूमज्ञानं यद् प्रकारः भवति तत्र धूमत्व प्रकारक ज्ञानमिदं भवति। कदाचित् तत्र धूलिपटलेपि भ्रमः भवितुमर्हति। तर्हि यत्र कुत्रचिदपि धूलिपटलेपि यदा भ्रमः भवति धूमस्य, तर्हि तत्र ज्ञानं यद्भवति धूमस्य तस्मिन् स्थले, तत्र कथं धूमस्य भानं स्यात्? स धूमः समायाति ज्ञानलक्षण सन्निकर्ष विधया। तत्र स्वीकर्तव्यम्। तथा च विशिष्ट बुद्धौ विशेषण ज्ञानस्य यत् कारणत्वं स्वीक्रियते तदपेक्षया ज्ञानलक्षणा प्रत्यासत्तेः किमपि भिन्न कारणत्वं यतोहि शब्दन्ति विशेषण ज्ञानकारणं भवति। तत् विशेषण ज्ञानं विशिष्ट ज्ञानं जनयति, परन्तु ज्ञानलक्षण सन्निकर्षः यः भवति तर्हि यस्य ज्ञानमस्ति तस्य विषयत्वमेव तत्र प्रदर्शयति, नान्यस्य कस्यचन विषयत्वम् इति अत्र अवगन्तव्यम्। अतः ज्ञानलक्षणा सन्निकर्षः न निषेद्धुं शक्यः, सर्वथापि स्वीकरणीयः। तत्र सन्ति बहूनि एतादृशानि उदाहरणानि। तत्र एवं कदाचित् प्रश्नः भवितुमर्हति यत् उभयत्र देवदत्तः इत्यत्र पुनश्च इदं रजतम् इत्यत्र शुक्तौ यदा इदं रजतम् इति ज्ञानं जायते तदा उभयत्रापि यदि तत्तायाः ज्ञानलक्षण सन्निकर्ष महिम्ना ज्ञानम्, अत्र तु रजतत्वस्य यदि ज्ञानलक्षण सन्निकर्ष महिम्ना ज्ञानम्, तर्हि उभयत्रापि समानैव परिस्थितिर्विद्यते। तर्हि किं कारणं यत् एकं ज्ञानं प्रमात्मकं भवति अपरं ज्ञानम् अप्रमात्मकं भवति? यथार्थता अपरस्य अयथार्थता किमर्थम्? तत्र एवं नैयायिकाः वदन्ति यद् वस्तुतः सोऽयं देवदत्तः इति यत् ज्ञानं भवति तस्य ज्ञानस्य प्रमात्मकता अस्मात् कारणात् भवति यत् तत्ता विशिष्टः देवदत्तः अस्ति। पुनश्च इदन्ता विशिष्टोऽपि स देवदत्तः अस्ति। तत्ता वैशिष्ट्यमेव तस्मिन् देवदत्ते भासते। अत्र स्थले इदमी रजतत्व वैशिष्ट्यं नास्ति। तस्मात् कारणात् इदं रजतम् इति यद् ज्ञानं भवति तज्ज्ञानं भ्रमात्मकं भवतु नाम, परन्तु सोऽयं देवदत्तः इत्यस्य ज्ञानस्य प्रमात्मकत्वे काचिदपि समस्या नास्ति। यतोहि तत्र तत्ता वैशिष्ट्यं विद्यते। अत्र तु इदमी रजतत्व वैशिष्ट्यं नास्ति। यदि अत्र रजतत्व वैशिष्ट्यं भवेत् तर्हि तत्र समाना स्थितिः स्यात्, परन्तु नैवमस्ति। यतोहि ज्ञानस्य यथार्थत्वं केवलं ज्ञानलक्षण सन्निकर्षस्य सत्ता असत्ता न निर्धारयति। अर्थात् ज्ञानलक्षण सन्निकर्षः विद्यते केनचित् सह, तर्हि तज्ज्ञानम् अप्रमात्मकमेव भविष्यति, प्रमात्मकं वा एव वा भविष्यति इति नास्ति। किन्तु तथा नास्ति चेदपि
तस्य प्रमात्मकत्वं ज्ञानलक्षणसन्निकर्षे सत्यपि तस्य प्रमात्मकत्वं भवितुमर्हति, ज्ञानलक्षणे असत्यपि तस्य प्रमात्मकत्वं न भवितुमर्हति। तर्हि एतत्तु सर्वत्रापि अनया दिशा एव ज्ञानलक्षणसन्निकर्षस्य विषये एतत् अवगन्तव्यं, यत्र सर्वत्रापि स्थले यत्र कुत्रचिदपि ज्ञानलक्षणसन्निकर्षः भवति तत्र तस्य अतीतः यः धर्मः, तत्ता वस्तुतः तत्र अतीतः धर्मः अस्ति, परन्तु तत्तायाः वैशिष्ट्यं यत्र भासते स देवदत्तः अतीतः नास्ति। पुनश्च स देवदत्तः तत्ता विशिष्टः विद्यते। इदं रजतम् इत्यत्र तु इदन्ता तत्र एवं अवगन्तुं शक्यते, कदाचित् उपलक्षणं भवति, किमपि विशेषणं भवति, तर्हि सः यः तस्मिन् काले नास्ति, यथा काकवत् देवदत्तस्य गृहं, काकवत् काके गतेपि काकवतः काकविशिष्टत्वेन काकवत्वेन देवदत्तगृहस्य भानं भवति। तथैव तत्तायाम् इदानीम् असत्त्वेपि तत्र तत्ता विशिष्टत्वेन तस्य देवदत्तस्य भानं तत्र भवति। अतएव इदं ज्ञानं प्रमात्मकं भवति, अन्यत्तु अप्रमात्मकं भवति। अतएव एतत् कुत्रचिदपि आवश्यकं नास्ति यत् ज्ञानलक्षणसन्निकर्ष विधया समायाति तस्य अप्रमात्मकत्वम् एव भवेत्, यत्तु ज्ञानलक्षणसन्निकर्ष विधया समायाति तस्य प्रमात्मकत्वम् एव भवेत्। तथा च ज्ञानलक्षणसन्निकर्षः एष एव यस्य विषये इदानीम् अस्माभिः प्रतिपादितं। धन्यवादः।